वयं संकेतिनः इति प्रसिद्धाः। संकेतिनः इति किमर्थं चेत् वयं पूर्वं वयमित्युक्ते मह्यं पूर्विकाः पूर्विकाः कुम्भकोणनगरो वर्तते किल, तन्मध्ये शङ्कोटै इति ग्रामः वर्तते। तत्रतः पञ्चवर्षशतादपि अधिकमिति मन्ये। तदा तत्रतः तद् ग्रामं शङ्कोटै ग्रामं त्यक्त्वा आगतवन्तः। तत्र सर्वे आगत्य प्रच्छिद्य यत्र कुत्र केचन गतवन्तः। अत्रापि केचन जनाः आगतवन्तः। पूर्वम् एवम् अत्र वासं कुर्वन् आसम्। नदी मध्ये तुङ्गानदी इति वर्तते। तुङ्गानदी मध्ये ग्रामस्थाः ये सन्तः अधीतवेदाः, शास्त्रपण्डिताः, आचारपण्डिताः, व्याकरण अध्येतारः ये सन्तः, ते अनुष्ठानादिकं वेदाध्ययनादिकम् इत्यादिकं नदी समीपे अध्ययनं कुर्वन् स्तः। अध्ययनं कुर्वन् आसम्। तदा कृष्णदेवराय राजा आसीत्। तस्य अधिकारसमयः तद्। तदा ग्रामं प्रति आगत्य पण्डितारं दृष्ट्वा, तत्र ये ब्राह्मणाः सन्तः तेषां दृष्ट्वा तेषां यत्किमपि दातव्यम् इति तेषां बुद्धिः आगतं। तदा एतद् ग्रामं भवद्भिः दास्यामि इति उक्तवान्। तदा ग्रामस्थाः न राजप्रतिग्रहं वयं न कुर्मः इति उक्तवन्तः। तदा तस्य त्र्यम्बकरायः इति मन्त्री आसीत् कृष्णदेवरायस्य। त्र्यम्बकरायस्य हस्तात् एतद् ग्रामं स्वीकृतं। तत्र मत्तूरु इति तस्य नाम अभवत्। मत्तूरु इत्युक्ते मुत्तिन ऊरु मत्तूरु इति एवं तस्य व्युत्पत्तिः एवं, मुत्तिन ऊरु मत्तूरु। तत्र वयं संकेतिनः शङ्कोटै ग्रामात् आगतवन्तः, तदर्थं संकेतिनः इति। तत्र ग्रामे सर्वे संकेतिभाषायामेव वार्तालापं कुर्वन्ति। तथापि ये केचन आगत्य संस्कृतभाषायां वार्तालापं करोति चेत् तदा तेषां सार्धं संस्कृतभाषायामेव वार्तालापं कुर्वन्ति। अध्येतारः अपि बहुजनाः सन्ति। अधीतः संस्कृतभाषाम् अधीत्य पण्डितारः अपि सन्ति। अध्ययनादिकमपि कुर्वन्ति। पाठशाला प्रवर्तते। तत्र वेदपाठशाला अपि अत्र अस्ति। तत्र पाठशालामध्ये संस्कृतभाषा, तत्र वेदाध्ययनं, कृष्णयजुर्वेदाध्ययनं, तत्र वेदान्तः इत्यादिकं प्रचलिष्यति। एवं ग्रामे अन्योन्योपि विषयाः सन्ति। अलं वा?